ನಮಸ್ಕಾರ ಬಂಧುಗಳೇ, ಇವತ್ತು ಸುಕರ್ಮಾಯೋಗದ ಗುರುವಾರ. ಹಾಗಾಗಿ ಇಂದು ನಾವು ಶ್ರೀಮತ್ ಶಂಕರಾಚಾರ್ಯರು ಬರೆದ ಶ್ರೀ ದತ್ತಾತ್ರೇಯ ಗುರುಗಳ ಮಂತ್ರವನ್ನು ಪಾರಾಯಣ ಮಾಡಿದ್ದೇವೆ. ಈ ಮಂತ್ರದ ಹೆಸರು ಶ್ರೀ ದತ್ತಾತ್ರೇಯ ಅಷ್ಟಚಕ್ರ ಬೀಜ ಮಂತ್ರ. ಇಂದು ಈ ಮಂತ್ರವನ್ನು ಶ್ರದ್ಧಾಭಕ್ತಿಯಿಂದ ಪಾರಾಯಣ ಅಥವಾ ಶ್ರವಣ ಮಾಡಿದರೆ ಚಿಂತಿತ ಫಲ ದೊರೆಯುತ್ತದೆ. ಅಸಾಧ್ಯ ಎಂದು ಅಂದುಕೊಳ್ಳುವ ಕಾರ್ಯದಲ್ಲೂ ಗೆಲುವು ಸಿಗುತ್ತದೆ. ಸಂಕಟದ ಪರಿಸ್ಥಿತಿಯಿಂದ ಮುಕ್ತಿ ಸಿಗುತ್ತದೆ ಮತ್ತು ಜೀವನದಲ್ಲಿ ಅಭಿವೃದ್ಧಿ ನೋಡ ಸಿಗುತ್ತದೆ. ಇಂದಿನ ಮನೆಮದ್ದು ಹೀಗಿದೆ. ಪಿತ್ತ ಹೆಚ್ಚಾಗಿ ವಾಂತಿಯಾಗುತ್ತಿದ್ದರೆ ಒಂದು ಲೋಟ ದಾಳಿಂಬೆ ರಸಕ್ಕೆ ಒಂದು ಚಮಚ ಸಕ್ಕರೆ ಹಾಗೂ ಸ್ವಲ್ಪ ಏಲಕ್ಕಿ ಪುಡಿಯನ್ನು ಹಾಕಿ ಚೆನ್ನಾಗಿ ಮಿಕ್ಸ್ ಮಾಡಿ ಸೇವಿಸಿ. ಇದನ್ನು ಕುಡಿಯುವುದರಿಂದ ವಾಂತಿ ಹಾಗೂ ತಲೆ ತಿರುಗುವಿಕೆ ಕಡಿಮೆಯಾಗುತ್ತದೆ. ಬಂಧುಗಳೇ, ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರದ ಬೆಲ್ ಬಟನ್ ಒತ್ತಿ ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನನ್ನು ಸಿಲೆಕ್ಟ್ ಮಾಡಿ. ನೀವು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿದರೆ ನಮಗೂ ಇನ್ನೂ ಹೆಚ್ಚು ವಿಡಿಯೋ ಮಾಡಲು ಸ್ಫೂರ್ತಿ ಸಿಗುತ್ತದೆ ಮತ್ತು ನಿಮಗೂ ನಮ್ಮ ಹೊಸ ವಿಡಿಯೋ ಅಪ್ಲೋಡ್ ಆದ ತಕ್ಷಣವೇ ಸಿಗುತ್ತದೆ. ಮಂತ್ರಶ್ರವಣ ಮಾಡುವಾಗ ಓಂ ಶ್ರೀ ದತ್ತಗುರುವೇ ನಮಃ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ. ಬಂಧುಗಳೇ, ಮಂತ್ರ ಪಾರಾಯಣವನ್ನು ಶುರು ಮಾಡೋಣ. चिन्तारत्नं चिद्घनपूर्णं द्विजराजं दत्तात्रेयं श्रीगुरुमूर्तिं प्रणतोऽस्मि। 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 चिन्तारत्नं चिद्घनपूर्णं द्विजराजं दत्तात्रेयं श्रीगुरुमूर्तिं प्रणतो अस्मि। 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 चिन्तारत्नं चिद्घनपूर्णं द्विजराजं दत्तात्रेयं श्रीगुरुमूर्तिं प्रणतो अस्मि।